ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः वरवरद सर्वजनं मे वशमानय स्वाहा। ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः शिवशक्त्यैकरूपिण्ये ओं नमः शिवाय। ओम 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 श्री गुरुभ्यो नमः मुगिलितल्ल वेणुगोपाल दत्तात्रेय नमः। ओम श्रीमात्रे नमः। ओम श्री ललितादेव्यै नमः। ललिता मूलमंत्र कवचम्। अस्य श्री ललिता कवच स्तवरत्नमन्त्रस्य आनन्दभैरवऋषिः अमृतविराट्छन्दः श्री महात्रिपुरसुन्दरी ललिता पराम्बा देवता। ऐं बीजं ह्रीं शक्तिः ह्रीं कीलकं मम श्री ललिताम्बा प्रसादसिद्ध्यर्थे श्री ललिता कवच स्तवरत्नमन्त्रजपे विनियोगः। करन्यासः ऐं अंगुष्ठाभ्यां नमः। ह्रीं तर्जनीभ्यां नमः। ह्रीं मध्यमाभ्यां नमः। ह्रीं अनामिकाभ्यां नमः। ह्रीं कनिष्ठिकाभ्यां नमः। ऐं करदलकरपृष्ठाभ्यां नमः। अंगन्यासः ऐं हृदयाय नमः। ह्रीं शिरसे स्वाहा। ह्रीं सुखायै वोषट्। ह्रीं कवचाय हों। ह्रीं नेत्रत्रयाय वौषट्। ऐं अस्त्राय पट् भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानं श्रीविद्याम्बरि पूर्णमेरुशिखरे बिन्दुत्रिकोणे स्थितां वागीशादिसमस्तभूतजननीं मञ्चे शिवाकारके कामाक्षीं करुणारसर्णवमयीं कामेश्वराङ्गस्थितां कान्तां किन्नय कामकोटिनिलयां श्रीब्रह्मविद्यां भजे। लमित्यादि पञ्चपूजां कुर्यात्। लं पृथ्वी तत्त्वात्मिकायै श्रीललितादेव्यै गन्धं समर्पयामि। हम् आकाशतत्त्वात्मिकायै श्रीललितादेव्यै पुष्पं समर्पयामि। यं वायुतत्त्वात्मिकायै श्रीललितादेव्यै धूपं समर्पयामि। रं वह्नितत्त्वात्मिकायै श्रीललितादेव्यै दीपं समर्पयामि। वं अमृततत्त्वात्मिकायै श्रीललितादेव्यै अमृतनैवेद्यं समर्पयामि। पञ्चपूजां कृत्वा योनिमुद्रां प्रदर्श्य अथ कवचं ककारः पातु शीर्षं मे एकारः पातु पालकम् ईकारश्चक्षुषी पातु श्रोत्रे रक्षेल्लकारकः ह्रीङ्कारः पातु नासाग्रं वक्त्रं वाग्भवसंज्ञिकः हकारः पातु कण्ठं मे सकारस्कन्ददेशकं ककारो हृदयं पातु हकारो जठरं तथा लकारो नाभिदेशन्तु ह्रीङ्कारः पातु गुह्यकं कामकोटः सदा पातु कटिदेशं ममावतु सकारः पातु चोरूमे ककारः पातु जानुनि लकारः पातु जङ्घे मे ह्रीङ्कारः पातु सौगुल्पगुल्भकौ सत्यकोटं सदा पातु पादौ रक्षतु सर्वदा मूलमन्त्रकृतं चैतत्कवचं यो जपेन्नरः प्रत्यहं नियतः प्रातस्तस्य लोकावचं वद। उत्तरन्यासः करन्यासः ऐं अंगुष्ठाभ्यां नमः। ह्रीं तर्जनीभ्यां नमः। ह्रीं मध्यमाभ्यां नमः। ह्रीं अनामिकाभ्यां नमः। ह्रीं कनिष्ठिकाभ्यां नमः। ऐं करदलकरपृष्ठाभ्यां नमः। अंगन्यासः ऐं हृदयाय नमः। ह्रीं शिरसे स्वाहा। ह्रीं शिखायै वषट्। ह्रीं कवचाय हों। ह्रीं नेत्रत्रयाय वौषट्। ऐं अस्त्राय फट् भूर्भुवः सुवरोमिति दिग्विमोक्तः इति ब्रह्मकृत श्रीललिता मूलमन्त्रकवचं सम्पूर्णम्। लोका समस्ता सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु।
ఓం శాంతి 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 స్వస్తి.